नेत्राद्रम्यां केशवाद्रमः नानाद्रमाद्रमः माधवाद्रमः गोविन्दाद्रमः विष्णवेर्मः मधुसूदनाद्रमः धृतवार्मः वामनाद्रमः श्रीधराद्रमः ऋषिकेशाद्रमः पुष्पनाद्रमः दामोदराद्रमः सन्नशाद्रमः वासुदेवाद्रमः प्रसन्नाद्रमः अनुरुद्धाद्रमः पुरुषोत्तमाद्रमः भक्तिद्रमः नारदपाद्रमः धनाद्रमः उपेन्द्राद्रमः निर्मः जगस्ताद्रमः अक्षत्रवासं दूसरे मनके कष्टोंडे उच्चस्तंत उदकधाराः जते भूमभारकाः जते सौरदना थे सुतराः कल्पये सुमन्त्रे कलेगे प्रपादे लक्ष्मीं जगतमार्गभारतानमायणा स्वस्त्रे सौरदनां नमस्ते दक्षिणाद्रे श्रीचरणो भागमासे कष्टपक्षे अध्यात्रयोदश्यां महाशिवरात्रिपूर्वदन्यां मात्रमात्रस्तोत्रमात्राः लक्ष्मीमात्रे शुभमात्रे शुभनक्षत्रे शुभयोगे शुभलग्ना एवं नैषधोजवित्राजां सुभगतो वृषिमासुतः चतुर्दशवनगोत्रो भवस्या विन्दनां सरिन्दनामदेशाद्रवत्याः अर्णामदेशाः सागरवत्याः शिवांसतः गोत्रोद्भवस्याः गोत्रोद्भवस्याः लक्ष्मीनारायणदेशाः लक्ष्मीनामदेशाः सागरवत्याः शिवांसतः गोत्रोद्भवस्याः वसुगोत्रोद्भवस्याः शिवांसदेशाः उत्तमनामदेशाः सागरवत्याः निर्मलोत्तमगोत्रोद्भवस्याः सूर्यदेशनामदेशाः भारतीयनामदेशाः सागरवत्याः कर्कबलगोत्रोद्भवस्याः धनादनामदेशाः द्रवत्याः कालीनामदेशाः सागरवत्याः मधुरगोत्रोद्भवस्याः हिरण्यकुमारनामदेशाः स्वप्नकेतनामदेशाः सागरवत्याः पौर्णमासगोत्रो उदयकुमारमासगोत्रो भवस्याः धनन्दनामदेशाः पद्मावतीनामदेशाः सागरवत्याः माधवस्याः नेत्राद्रम्यां केशवाद्रमः नानाद्रमाद्रमः माधवाद्रमः गोविन्दाद्रमः विष्णवेर्मः मधुसूदनाद्रमः धृतवार्मः वामनाद्रमः श्रीधराद्रमः ऋषिकेशाद्रमः पुष्पनाद्रमः दामोदराद्रमः सन्नशाद्रमः वासुदेवाद्रमः प्रसन्नाद्रमः अनुरुद्धाद्रमः पुरुषोत्तमाद्रमः भक्तिद्रमः नारदपाद्रमः धनाद्रमः उपेन्द्राद्रमः निर्मः जगस्ताद्रमः अक्षत्रवासं दूसरे मनके कष्टोंडे उच्चस्तंत उदकधाराः जते भूमभारकाः जते सौरदना थे सुतराः कल्पये सुमन्त्रे कलेगे प्रपादे लक्ष्मीं जगतमार्गभारतानमायणा स्वस्त्रे सौरदनां नमस्ते दक्षिणाद्रे श्रीचरणो भागमासे कष्टपक्षे अध्यात्रयोदश्यां महाशिवरात्रिपूर्वदन्यां मात्रमात्रस्तोत्रमात्राः लक्ष्मीमात्रे शुभमात्रे शुभनक्षत्रे शुभयोगे शुभलग्ना एवं नैषधोजवित्राजां सुभगतो वृषिमासुतः चतुर्दशवनगोत्रो भवस्याः सरिन्दनामदेशाद्रवत्याः अर्णामदेशाः सागरवत्याः शिवांसतः गोत्रोद्भवस्याः वसुगोत्रोद्भवस्याः लक्ष्मीनारायणदेशाः लक्ष्मीनामदेशाः सागरवत्याः शिवांसतः गोत्रोद्भवस्याः वसुगोत्रोद्भवस्याः शिवांसदेशाः उत्तमनामदेशाः सागरवत्याः निर्मलोत्तमगोत्रोद्भवस्याः सूर्यदेशनामदेशाः भारतीयनामदेशाः सागरवत्याः कर्कबलगोत्रोद्भवस्याः धनादनामदेशाः द्रवत्याः कालीनामदेशाः सागरवत्याः मधुरगोत्रोद्भवस्याः हिरण्यकुमारनामदेशाः स्वप्नकेतनामदेशाः सागरवत्याः पौर्णमासगोत्रो उदयकुमारमासगोत्रो भवस्याः धनन्दनामदेशाः पद्मावतीनामदेशाः सागरवत्याः माधवस्याः सुरहागणाधिपतिर्मः अमृतपरशनमृतभागरे जामे ओम प्राणाय स्वाहा वाय स्वाहा ओम ज्ञानाय स्वाहा अमृताय स्वाहा ओम प्रमाय स्वाहा मध्य विद्याविमानं समर्पयामि तावुषं समर्पयामि स्वप्रक्षालयामि सर्वप्रक्षालयामि शुद्धामारोहणं समर्पयामि भूमि प्रेषणपुरे नागमल्लिदले प्रमुक्ताजुर्माजितताम्बूलं तदेव शरां शिवहागणाधिपते महाताम्बूलाभ्यर्चनां समर्पयामि अदकपूर्णनीराजनम् धारयामि नमस्करोमि जबलो गणेश भगवान की नमो गणपते नमः प्रमथर्वय नमस्ते सर्वोदराय गणताय गणराजने सर्वदाय सेवतमोहनं प्रियाहीनं भक्तिहीनं गणाधिपा
यत्पूजितं मया देव परिपूर्णं तदस्तुते अनेन आवाहन शरदब्रह्मणा प्रवाद्याश्रमं श्रीगणाधिदेवतादुपितादुपदन्ना वरदा भगवतो वक्रदुष्टमहाकाय सूर्यगणसमप्रभानन्दचन्द्रमेधः सर्वकार्ये सर्वदा गणाधिदेवतास्थानं प्रवेशयामि शोभनार्थे पुनरागमनाय च तदा दोषध्यर्थं वृद्ध्यर्थं शान्त्यर्थमुपजयार्थं महानैः सह स्वस्तपुण्याः वादनं करिष्ये ओम महेश्वर पुत्रेन्द्रमं यज्ञमविक्रमा प्रदानो बरे भवेः ओषधय स्वप्नन्ते दोमन साराज्ञा आदिश्य ग्रह ब्राह्मणस्मनोराज प्राणयान्ते कामनिषे सुधाम पवित्रे बलिहिष्णे उते रंगेश वर्तते सुमन्मे गंगे जमुने सरस्वती सत्रिस्तोमनो सुधामनश्रिया असज्ञयामृतजतस्राजे गेयाजुलस्यार्जोपरा अश्वत्थेवो ऋषुनं प्रणेवो वसुदक्रा गौभानदिक्रा व्यस्तनवदपूर्वं यास्प्रणेर्यामलवस्मायासपस्प्रेः बृहस्पतिप्रसूदास्थानो वञ्चन्मदोहतः याप्रणेर्यामलवस्मायासपस्प्रेः बृहस्पतिप्रसूदास्थानो वञ्चन्मदोहतः उमङ्गे अमृतस्यदेहमवचार्यया स्वामवस्त्राणिके अस्मिन् प्राङ्गणे ओं पूर्वस्वः वर्णमावाहयामि भावयामि पूरयामि वास्तो ओष्णे प्रजाने तस्मान् स्वादेशोर्वेव भवानः तद्देवहे तद्धर्मग्रस्तदन्नजयधर्मप्रयशुद्धुस्ते अस्मिन् दक्षिणकृते ओं पूर्वस्वः वास्तुपुरुषमावाहयामि ब्रह्मविज्ञानं सर्वपुरस्ताद्विसर्जो वेदामः समुद्र्याभमानसविष्ठाप्रत्रयावृद्धः सत्योत्तरकृते ओं पूर्वस्वः ब्रह्मावाहयामि स्थापयामि पूरयामि वर्णवास्तुते रक्षाबंधन मुहूर्त सुमुहूर्तो वस्तु अस्मिन् मुहूर्तकाले सूर्यादिरामदानाग्रहाणामत्यन्त आनुकूल्यबलसिद्धिरस्तु అమ్మ అందరికీ కంకణాలు వస్తాయమ్మ అందరు ఇక్కడ ఉన్నవాళ్ళే కట్టుకోండి అది అందరూ కూడా నమస్కారం చేస్తూ చెప్పండి మమ సౌత స్పార్త నిత్య నైమిత్తిక శ్రావ్య కర్మ అనుష్ఠాన అధికార యోగ్యత సిద్ధ్యర్థం గృహస్థ ఆశ్రమ ధర్మ స్వీకార యోగ్యత సిద్ధ్యర్థం लोककल्पते नमः मुक्ताद्रभयमवीरधवच्छादेव ते प्रेक्षणेः युक्तावत्करवत्करतर्वणात्तप्पात्परमात्मनां गायत्रीं वरदाभयाकुशलतां कुशभक्तमालङ्करां शङ्खं च कर्मदानन्दैवत्मस्ते नमहन्ते धरे योगेवस्त्रदास्मानं ध्येय धर्मादिगोचराः त्रयोदशस्तपदद्धरदर्शनकरेण्यतमास्महे रात्रि सावित्री सरस्वती नमः सर्वगुणार्थे क्षमापणमिस्तानां समर्पयामि आचम्या और स्वामवार के आचमन చేసినట్టుగా మూడుసార్లు గురించి చేసుకోవచ్చు आचम्या ओम नमः स्वाहा ओम शंकराय स्वाहा ओम शांताय स्वाहा नमस्ते जगदराय అందరూ కూడా యజ్ఞముగా నమస్కారం చేస్తూ చెప్పండి యజ్ఞోపవీతం परमं पवित्रं प्रजापते यत् सहजं पुरस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलम् अस्तु तेजः मूलं सरकार गुण ओम यज्ञोपवीतं परमं पवित्रं प्रजापते यत् सहजं पुरस्तात् आयुष्यमग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतधारणः प्रस्तुतः अस्तु अस्मिन् पुनः प्रकारे सूर्यादीनां प्रजप्रधानां गणपतिप्रदत्तगौणां अमृतावसलवते तपस्तेजा अमृतावधानवते दाता सभी नमस्कार చేస్తూ చెప్పండి మమ ఆచంద్రారణ రేఖ వైశేషిక సుఖ సౌభాగ్య శోభన పరంపర అవాప్తి अर्थम एकविंशति संख्यात उभयगुण वंशोद्धार महादान अंतर्भूत सालकृत हिरण्योदक यज्ञादानम अहम करिष्ये आरवालो मोवाड़ चंद्र नील वस्तु
ज्ञातः पुण्यं पुण्याहं वाचयिष्ये वाचनां प्रजनने भस्मयामदेवाः प्रजन्मस्य मातृलेत्राः त्रेण्ये स्वस्वागं तत्रोभिः सुसेवनेन तद्रायोः निर्णादाद्रवशस्त्रस्य द्रवनादासनस्य प्रियं सुता निर्णादादिरदेवसन्मातृनादादीर्घमायोः श्रुताभस्तात्तात् श्रुताभ्रष्टात् श्रुतोत्तरात्तात् श्रुताधरात्तात् श्रुतार्थं सर्वदानं सर्वाणो दीर्घमायोः नमो नमो भूतदाय मानवः केतुदा वैचक्रे भागदेवेभ्यो तदातारचन्द्रमाः दीर्घमायोः आभवन्त जगते दीर्घायुष्मायुष्ये यस्मात् सप्तभागावत्सरे भूर्लोक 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 महालोक त्रलोक त्रयोनाभ्यासा शुद्धार्लोकतरे अमरावत्यो भगवते भगवते रेवते धर्ते गान्धर्वते नासे वस्त्रनावत्यादि उदयनां मुञ्जपरीराते हरिश्चन्द्ररात्रे रेकवाकभोजराजा भुजभुजभो कौकाले गंगावाला सत्रसमुद्रपर्यन्तङ्गद्रागे स्वसहस्रावतारे देवानावृतकरोदवा शिवसुन्दरकाले ब्रह्मलोकवचनाभृगर्भम् रे सूर्यमङ्गलपर्यन्तङ्गद्रागे स्वसहस्रावतारे देवावृतकरोदवा समुद्रकाले ब्रह्मलोकवचनाभृगर्भम् रे सूर्यमङ्गलपर्यन्तङ्गद्रागे स्वसहस्रावतारे देवावृतकरोदवा समुद्रकाले ब्रह्मलोकवचनाभृगर्भम् माधे मङ्गलपर्यन्तङ्गद्रागे स्वसहस्रावतारे संसार चक्रेस्मिन् चित्र विचित्र ताभिः कर्म गतिभिः अनेकधा इदानीं मनुष्यजन्म प्राप्तवतः मम बाल्य यौवन कौमार वृद्धत्वेषु जागृत सप्त अवस्थासु मनोवाक्काय इन्द्रियै व्यापारैः रहसि प्रकाशेत ज्ञानदो अज्ञानतश्च मया सह दश पूर्वेषां दश अपरेषां मत् वंश्यानां पितॄणां नरकात् उत्तीर्य शाश्वत ब्रह्मलोके विद्या विलास सिद्ध्यर्थं त्रिगुणे कृत अग्निष्टोम अतिरात्र आप्तोद्याम सान्तपर राजपेद पौण्डरीक अश्वमेधादि संपूर्ण शतक्रतु फल सिद्ध्यर्थं स निरञ्जोदक कन्यादानम् अहं करिष्ये कन्याकरण संपन्ना करदाभरणेभ्यः दास्यादुस्त्रयतुभ्यः ब्रह्मलोके निवेशः कन्येत्मान् गोभोजा कन्ये देहवास्त्रयोः कन्ये भेदोभोजा पुत्राणां मोक्षमां प्रयात् विश्वोत्तर पञ्चभूताः विश्वोत्तर पंचभूता साक्षिण्या सर्वदेवता इमां कन्या प्रदास्यामि पितॄणां तारणाय कन्या सारं कृता सात्वे सुशीलाय सुधीमते प्रयतोऽहं प्रयच्छामि धर्म कामार्थ सिद्धये ఇప్పుడు స్వామివారి తాతగారి పేరు ముత్తాతగారి పేరు నాన్నగారి పేరు ఇక అమ్మవారి నాన్నగారి పేరు తాతగారి పేరు ముత్తాతగారి పేరు వీళ్ళందరి పేరు వస్తుంటే వింటూ ఉండండి. ఓం కృష్ణార్పయంతం గోబ్రాహ్మణే ధర్మం భవతు సత్యో రామదేవ అఘోపుత్రో దేశా సంచారమే ప్రమాదన పరజగోత్రో భవస్యః పరజోధర్మాత్రే కృష్ణార్పయంతం గోబ్రాహ్మణే ధర్మం భవతు सत्यो रामदेव अघोपुत्रो देशा संचारमे प्रमादन परजगोत्रो भवस्यः काशी विश्वेश्वरः पौत्राय कृष्णार्पयन्तं गोब्राह्मणे धर्मं भवतु सत्यो रामदेव अघोपुत्रो देशा संचारमे प्रमादन परजगोत्रो भवस्यः रामकेश्वरः पुत्राय कृष्णार्पयन्तं गोब्राह्मणे धर्मं भवतु सत्यो रामदेव अघोपुत्रो देशा संचारमे प्रमादन परजगोत्रो भवाय चंद्रमौलेश्वर स्वामी साक्षात् उमामहेश्वर स्वामी
यशो देहि विशो देहि या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै मांगल्य तंतुनारेण लोकरक्षण हेतुना कंठे बध्नामि सुभगे साजीव शरणा शतम् ओम मांगल्य तंतुनारेण लोकरक्षण हेतुना कंठे बध्नामि साजीव शरणा शिवो मे अस्तु सदा शिवो वेदो तत्त्वमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणमस्कारान् समर्पयामि पुरःपूजां करिष्ये तत्रैनाचार्यामि कामनाभ्यां विजयामि वृद्धं दर्शयामि इदं श्रावयामि आध्वर्यानारोहयामि स्वानारोहयामि पिडानारोहयामि सुभद्रारोहयामि देवोपचारशक्तोपचार भक्तोपचारभूता समर्पयामि यस्तस्मृत्यानामोक्त्यादुः पूजा क्रियादिषु गुणसम्पूर्णाञ्चारसद्योपण्डे समर्पितं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे अनेन सांग सपरिवार श्री गंगा पार्वती समेत श्री चंद्रमौलेश्वर स्वामी शांति कल्याण महोत्सव पूजनेन भगवान् सर्वात्मकः सर्वं श्री परमेश्वर अर्पिता अस्तु यत्फलं श्री परमेश्वरार्पणमस्तु आत्मात्मं सृजापतिस्सहजला प्राणाशरीरं ग्रहम् पूजाते विदजोपभोगरचना निद्रापमादिस्थितिः सञ्चारः ब्रह्मणो वेदामृतेनामृताम्बुरे तस्मै ब्रह्मणब्रह्मादाजस्येतं प्रजान्तुः भागभेदेनैवेन प्रणिते ब्राह्मणारुषेदमुद्धरेत् ब्राह्मणो वे सर्वा देवताः सर्वाभिरेवेन देवताभिरुद्धरते यावति यर्वे देवतास्ताः सर्वा वेदविदब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो वेदवे नमस्कुर्यामः श्रीलङ्के तदेवेदा एव देवता प्रीणाति पर्याप्यानन्दाय विप्रवक्तामादरात्मवत्